47 सर्गः। अक्षकुमारवधः। सेनापतीन् पञ्चसतु प्रमापितान् हनूमता सानुचरान् सवाहनान् निशम्य राजा समरोद्धतोन्मुखम् कुमारमक्षम् प्रसमैक्षताग्रतः। स तस्य दृष्ट्यर्पण सम्प्रचोदितः प्रतापवान् काञ्चन चित्रकार्मुकः समुत्पपाताथ सदस्युदीरितो द्विजातिमुख्यैर्हविषेव पावकः। ततो महान् बालदिवाकरप्रभम् प्रतप्त जाम्बूनदजालसन्ततम् रथम् समास्थाय ययौ स वीर्यवान् महाहरिं तं प्रति नैरृतर्षभः। ततस्तपः सङ्ग्रह सञ्चयार्जितम् प्रतप्त जाम्बूनदजालशोभितम् पताकिनं रत्नविभूषितध्वजम् मनोजवाष्टाश्ववरैः सुयोजितम् सुरासुराधृष्यमसङ्गचारिणम् रविप्रभं व्योमचरं समाहितम् सतूर्णमष्टासि निबद्धबन्धुरम् यथाक्रमावेशितशक्तितोमरम् विराजमानं प्रतिपूर्णवस्तुना सहेमदाम्ना शशिसूर्यवर्चसा दिवाकराभं रथमास्थितस्ततः स निर्जगामामरतुल्यविक्रमः। स पूरयन् खं च महीं च साचलाम् तुरङ्गमातङ्गमहारथस्वनैः बलैः समेतैः सहितोरणस्थितम् समर्थमासीनमुपागमत्कपिम्। सतं समासाद्य हरिं हरिक्षणो युगान्तकालाग्निमिव प्रजाक्षये अवस्थितं विस्मितजातसम्भ्रमः समैक्षताक्षो बहुमानचक्षुषा। स तस्य वेगं च कपेर्महात्मनः पराक्रमं चारिषु रावणात्मजः विचारयन् स्वं च बलं महाबलो युगक्षये सूर्य इवाभिवर्धते। स जातमन्युः प्रसमीक्ष्य विक्रमं स्थिरं स्थितः संयति दुर्निवारणं समाहितात्मा हनुमन्तमाहवे प्रचोदयामास शरैस्त्रिभिः शितैः। ततः कपिं तं प्रसमीक्ष्य गर्वितं जितश्रमं शत्रुपराजयोर्जितम् अवैक्षताक्षः समुदीर्णमानसः स बाणपाणिप्रगृहीतकार्मुकः। स हेमनिष्काङ्गदचारुकुण्डलः समाससादाशु पराक्रमः कपिम् तयोर्बभूवाप्रतिमः समागमः सुरासुराणामपि सम्भ्रमप्रदः। ररास भूमिर्न तताप भानुमान् ववौ न वायुः प्रचचालचाचलः कपे कुमारस्य च वीक्षसंयुगम् ननाद चौद्यौरुदधिश्च चुक्षुभे। ततः स वीरः सुमुखान् पतत्रिणः सुवर्णपुङ्खान् सविषानिवोरगान् समाधिसंयोगविमोक्षतत्त्ववित् शरानथ त्रीन् कपिमूर्ध्न्यपातयत्। स तैः शरैर्मूर्ध्नि समनिपातितैः क्षरन्नसृद्दिग्धविवृत्तलोचनः नवोतितादित्यनिभः व्यरोचतादित्य इवांशुमालिकः। ततः स पिङ्गाधिपमन्त्रिसत्तमः समीक्षतं राजवरात्मजं रणे उदग्रचित्तायुधचित्रकार्मुकं जहर्ह चापूर्यत चाहवोन्मुखः। समन्दराग्रस्त इवांशुमालिको विवृद्धकोपो बलवीर्यसंयुतः कुमारमक्षं सबलं सवाहनं ददाह नेत्राग्निमरीचिभिस्तदा। ततः स बाणासनचित्रकार्मुकः शरप्रवर्षो युधि राक्षसाम्बुदः शरान्मुमोचाशु हरीश्वराचले बलाहको वृष्टिमिवाचलोत्तमे। ततस्कपिस्तं रणचण्डविक्रमम् विवृद्धतेजो बलवीर्यसञ्चयम् कुमारमक्षं प्रसमीक्ष्य संयुगे ननादहर्षाद्घनतुल्यनिस्वनः सबलभावाद्युधिवीर्यदर्पितः प्रवृद्धमन्युक्षतजोपमेक्षणः समाससादाप्रतिमं कपिं रणे गजो महाकूपमिवावृतं तृणैः स तेन बाणैः प्रसभं निपातितैः चकारनादं घननादनिस्वनः समुत्पपाताशु नभः समारुतिः भुजोरिविक्षेपणघोरदर्शनः समुत्पतन्तं समविद्रवद्बली स राक्षसानां प्रवरप्रतापवान् रथीरतिश्रेष्ठतमः किरं शरैः पयोधरः शैलमिवाश्मवृष्टिभिः सताञ्चरांस्तस्य विमोक्षयन् कपिः चचारवीरपथि वायुसेविते शरान्तरे मारुतवद्विनिष्पतन् मनोजवः संयति चण्डविक्रमः तमात्तबाणासनमाहवोन्मुखम् खमास्तृणन्तं विविधैः शरोत्तमैः अवैक्षताक्षं बहुमानचक्षुषा जगामचिन्तां च समारुतात्मजः ततैः शरैर्भिन्नं भुजान्तरः कपिः कुमारवीर्येण महात्मना नदन् महाभुजः कर्म विशेषतत्त्ववित् विचिन्तयामास रणे पराक्रमम् अबालवद्बालदिवाकरप्रभः करोत्ययं कर्म महन्महाबलः न चास्य सर्वाहवकर्मशोभिनः प्रमापणे मे मतिरत्र जायते। अयं महात्मा च महांश्च वीर्यतः समाहितश्चातिसहश्च संयुगे असंशयं कर्म गुणोदयादयं सनागयक्षैर्मुनिभिश्च पूजितः पराक्रमोत्साह विवृद्धमानसः समीक्षते मां प्रमुखागतस्थितः पराक्रमो ह्यस्य मनांसि कम्पयेत् सुरासुराणामपि शीघ्रगामिनः न खल्वयं नाभिभवेदुपेक्षितः पराक्रमो ह्यस्य रणे विवर्धते प्रमापणं त्वेव ममास्य रोचते न वर्धमानोऽग्निरुपेक्षितुं क्षमः इति प्रवेगं तु परस्य तर्कयन् स्वकर्मयोगं च विधाय वीर्यवान् चकारवेगं तु महाबलस्तदा मतिं च चक्रेस्य वधे महाकपिः स तस्य तानष्ट हयान् महाजवान् समाहितान् भारसहान् विवर्तने जघान वीरपथि वायुसेविते तलप्रहारैः पवनात्मजः कपिः ततस्तलेनाभिहतो महारथः स तस्य पिङ्गाधिपमन्त्रिनिर्जितः प्रभग्ननीडः परिमुक्तकूबरः पपात भूमौ हतवाजिरम्बरात् स तं परित्यज्य महारथो रथं सकार्मुकः खड्गधरः खमुत्पतन् ततोऽभियोगादृषिरुग्रवीर्यवान् विहाय देहं मरुतामिवालयम् ततः कपिस्तं विचरन्तमम्बरे पतत्रिराजा निलसिद्धसेविते समेत्य तं मारुततुल्यविक्रमः क्रमेण जग्राह स पादयोर्दृढम् स तं समाविध्य सहस्रशः कपिर्महोरगं गृह्य इवाण्डजेश्वरः मुमोच वेगान् पितृतुल्यविक्रमो महीतले संयति वानरोत्तमः स भग्नबाहुरुकटीशिरोधरः क्षरन्न शृङ्निर्मथितास्थिलोचनः प्रभिन्नसन्धिप्रविकीर्णबन्धनो हतः क्षितो वायुसुतेन राक्षसः। महाकपिर्भूमितले निपीड्य तं चकार रक्षोऽधिपतेर्महद्भयम् महर्षिभिश्चक्रचरैर्महाव्रतैः समेत्य भूतैश्च सयक्षपन्नगैः सुरैश्च सेन्द्रैर्भृशजातविस्मयैः हते कुमारे स कपिर्निरीक्षितः निहत्य तं वज्रिसुतोपमं रणे कुमारमक्षं क्षतजोपमेक्षणम् तदेव वीरोऽभिजगामतोरणम् कृतक्षणकाल इव प्रजाक्षये। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे अक्षकुमारवधो नाम 47 सर्गः।